विमुक्तं स्वाहा। ॐ यामेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ मेधां यां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ या मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। ॐ यां मेधां देवगणा पितरं च उपास्ते तया मामेधां विनुकुरु स्वाहा। चला। धिया पुता सब बैठ जो। एना कऽ लकुश, एना कऽ, एना कऽ, एना कऽ। चलिए, गोर लागि गेलै। ओहिमे तिल दियौ बौआ लग, तिल कनि ढार। गोर लागि गेलै, गोर लागि पैसा। पैसा रखने रह, बाद में चढ़बिहे ओतऽ नाना लग, बाबा लग, बाबा लग चढ़बिहे। एहन लवकुश देखी तऽ, लवकुश, लवकुश। ॐ आपो ज्योतिरसोऽमृतं ब्रह्मो स्वः स्वाहा। ॐ आपो ज्योतिरसोऽमृतं ब्रह्मो स्वः ॐ स्वाहा। ॐ आपो ज्योतिरसोऽमृतं ब्रह्मो स्वः ॐ स्वाहा। ॐ आपो ज्योतिरस।